प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च अथ पुण्याहं पञ्चावरान् श्रोत्रियाणाहुय अभिपूजयते आचार्यः करकन्दाराः सिद्ध्यद्विरापूज्य दारासु दत्तसुजमानशेषु सरत्सरित्सु परिपूरितेषु अवो विगृह्णन् प्रतिपादयिष्ये ऋणोमि दत्तागं सुजरगं सुजर्म इदमापश्शिवा शिवतमा शान्ता शान्ततमा शुभा शुभतमा पूता पूततमा पुण्या पुण्यतमा मेथ्या मेथ्यतमा मृता मृतरसाः उता ब्रह्म पवित्रेण उता सूर्यस्य रश्मिभिः सर्वतीर्थजलं पुण्यं पावनं सर्वकारणं विष्णुपादोद्भवं शुद्धं सर्वमङ्गलदायना ब्रह्मणा समृतं यस्य मन्त्रभूतं स्वभावहं कावेरी तुंगभद्रा च कृष्णवेणी च गौतमी भागीरथी विख्याता पंचगंगा प्रकीर्तिताः ఒక్కొక్కడు పూలు తీసుకొని ఒకళ్ళు చిల్లర డబ్బులు తీసుకొని ఒక లక్షలు తీసుకొని చిల్లర డబ్బులు ఒకళ్ళు పూలు ఒక లక్ష పూలు అంటే చూడదు ఇడియా ఉండయ్యా ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकं वन्दनात् मृत्योर्मुक्षे यमामृतात् ओम परमेश्वरमावाहयामि ओम दिव्यमावाहयामि ओम केदारेश्वरमावाहयामि याजामि समर्पयामि आवाहयामि पुष्पेण आसनं परिकल्पयामि केदारेश्वर स्वामिने नमः पुष्पेण आसनं परिकल्पयामि ओम ब्रह्माणमावाहयामि తీసుకోవాలి ఒకటి తర్వాత ఒకటి తీసుకోవాలి ఈ అక్షంతో తీసుకొని మీరు పూజ బ్రహ్మణే నమః ఓం ఇంద్రాయ నమః ఓం అగ్నయే నమః ఓం అగ్నయే నమః ఓం యమాయ నమః ఓం నిరృతయే నమః ఓం వరుణాయ నమః ఓం వాయవే నమః ओम कुबेराय नमः ओम ईशानाय नमः नानाविध परिमलपत्र पुष्पाक्षतान् समर्पयामि ब्रह्मादि अष्टदिक्पालक देवताय नमः नवग्रह देवताय नमः कलिशाधिष्ठान देवताय नमः केदारेश्वर स्वामिने नमः याजामि ध्यानं समर्पयामि आवाहयामि पुष्पेण आसनं परिकल्पयामि ओम केदारेश्वर स्वामिने नमः वस्त्रयुग्मं समर्पयामि केदारेश्वर स्वामिने नमः यज्ञोपवीतार्थम् अक्षतान् समर्पयामि केदारेश्वर स्वामिने नमः आभरण अलंकरणार्थं पुष्पाक्षतान् समर्पयामि केदारेश्वर स्वामिने नमः पार्वती परमेश्वराय नमः यज्ञोपवीतार्थं मांगल्य पूजाञ्च आर्धम अक्षतान् समर्पयामि ओम केदारेश्वर स्वामिने नमः सर्वोपचारान् समर्पयामि गंधं తీసుకొని చల్లండి गंधद्वारान्तरादर्शान् नित्यपुष्टाङ्करेक्षणे ईश्वरेकं सर्वभूतानां त्वामि होभक्वजे श्रियं श्रीगन्धान् धारयामि परिमళ ధూపమాగ్రాపయామి కడ్డీలు తీసుకొని చూపించండి इमे धूपाश्रमिनो दिव्यधूपा दिवासिताः उता ब्रह्म पवित्रेण उता सूर्यस्य परिमळ धूपमाग्रापयामि प्रत्यक्ष दीपं दर्शयामि समर्पयामि आचमनीयं समर्पयामि కాళ్ళు కడుక్కొని రా యాడికి రావురా యాడికి వెళ్ళే మరి తీస్తుందిగా ముందు వీడియోనే ఇది तत्सवितर्वरेण्यं भर्गो